नमस्सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 21 पाठः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ 10 श्लोकान् पठामि। अकाले बोधितो भ्रात्रा प्रियस्वप्नो वृथा भवान् रामेषुभिरितीवासौ दीर्घनिद्रां प्रवेशितः। इतराण्यपि रक्षांसि पेतुर्वानरकोटिषु रजांसि समरोत्थानि तच्छोणितनदीष्विव। निर्ययावथ पौलस्त्यः पुनर्युद्धाय मन्दिरात् अरावणमरामं वा जगदद्येति निश्चितः। रामं पदातिमालोक्यं लङ्केशं च वरूथिनं हर्युग्यं रथं तस्मै प्रजिघाय पुरन्दरः। तमाधूतध्वजपटं व्योमगङ्गोर्मिवायुभिः देवसूतभुजालम्बी जैत्रमध्यास्तराघवः। मातलिस्तस्य माहेन्द्रम् आमुमोच तनुच्छदम् यत्रोत्पलदलक्लैब्यम् अस्त्राण्यापुः सुरद्विषाम्। अन्योन्यदर्शनप्राप्त विक्रमावसरं चिरात् रामरावणयोर्युद्धं चरितार्थम् इवाभवत्। भुजमूर्धोर्बाहुल्यादेकोऽपि धनुदानुजः ददृशे ह्ययथा पूर्वो मातृवंश इव स्थितः। जेतारं लोकपालानां स्वमुखैर्रचितेश्वरम् रामस्तुलितकैलासम् अरातिं बह्वमन्यत। तस्य स्फुरति पौलस्त्यः सीतासङ्गमशंसिनी निचखानाधिकक्रोधः शरं सव्येतरे भुजे। रामेण कुम्भकर्णः हतः इति यावत् कथाभागः अस्माभिः दृष्टः अस्ति। इदानीम् अग्रे सरामः। रघुवंशस्य 12 सर्गस्य 82तमः श्लोकः। इतराण्यपि रक्षांसि पेतुर्वानरकोटिषु रजांसि समरोत्थानि तच्छोणितनदीष्विव। कुम्भकर्णादनन्तरम् अनेके अन्ये राक्षसाः अपि मृत्युं प्राप्तवन्तः इत्येव अत्र आशयः अस्ति। इतराणि अपि रक्षांसि पेतुः वानरकोटिषु रजांसि समर उत्थानि तत् शोणितनदीषु इव इति पदच्छेदः। किं क्रियापदं? पेतुः। पेतुः वानरकोटिषु। पेतुः इति क्रियापदम् अपतन्। पत इति धातोः लिट् लकारस्य प्रथमपुरुषस्य बहुवचनमस्ति। रक्षांसि पेतुः इति रक्षांसि इत्यस्य इदं क्रियापदम्। के पेतुः? इतराणि अपि रक्षांसि। अन्ये राक्षसाः अपि अपतन्। इतराणि इति सर्वनामशब्दः अस्ति। अन्ये नपुंसकलिङ्गस्य बहुवचनं। किमर्थं? रक्षांसि इत्यत्र विद्यमानं रक्षस् इति प्रातिपदिकमपि सकारान्त नपुंसकलिङ्गम्। अतः रक्षांसि इतराणि। कुम्भकर्णा वास् डेड, मेघनादा वास् डेड। इतराणि अपि रक्षांसि अपतन्। दे आल्सो फेल् डौन्। कुत्र? वानरकोटिषु। वानरः इत्युक्ते कपिः, कोटिः इति संख्याभेदः। 1 crore, 100 lakhs. सो वानराणां कोटिः इति वानरकोटिः। एककोटिसङ्ख्याकाः वानराः तत्र आसन्। एतेषां सर्वेषां समूहः। एतादृशाः अनेके समूहाः आसन्। अतः वानरकोटिषु इति बहुवचनं क्रियते। अतः अत्र प्योर संख्या, संख्यानम् इत्यस्मिन् अर्थे अत्र कोटि शब्दः प्रयुक्तः अस्ति। सो मोस्ट ऑफ यू नो संख्यास कैन बी यूज्ड इन 2 सेंसेस, संख्येय एंड संख्यान। सो व्हेन यू से विंशतिः जनाः, तत्र संख्येयम् इत्यस्मिन् अर्थे संख्यावाचकः शब्दः प्रयुज्यते। तत्र नित्यम् एकवचने एव प्रयोगः भवति। परन्तु जनानां विंशतिः, जनानां विंशति, जनानां विंशतयः, अनेन प्रकारेण यदा संख्यावाचकः शब्दः प्रयुज्यते तत्र संख्यानं प्योर्ली न्यूमेरिक एंटिटी इत्यस्मिन् अर्थे सः शब्दः प्रयुज्यते। तत्र त्रिषु अपि वचनेषु रूपाणि भवन्ति। अतः अत्र वानरकोटिषु एककोटिसङ्ख्याकः एकः समूहः। एतादृशाः अनेके समूहाः आसन्। तेषु एते सर्वे राक्षसाः,
ये शस्त्रैः हताः आसन् ते अपतन् इति आशयः. So that is the meaning of the first line. वानरकोटिषु इतराणि अपि रक्षांसि पेतुः. इदानीं द्वितीयायां पङ्क्तौ उपमया तस्य विवरणं दीयते. कथम idam patanam drishyate sma. So how is this falling of Rakshasas in that battlefield being compared to or being described? Samarothani rajamsi tat shonita nadishu. When the fierce battle was going on, dust particles rise in the sky, and then these dust particles fall back into that river of blood which is now seen on the ground. So yatha te dhulikanaha ityukte rajamsi yatha patanti tathaiva raktasya nadishu ete rakshasaha apatan iti atra upama diyate. Samarothani rajamsi. Samarothani. समरे उत्थानि. समरः इत्युक्ते रणम्. उत्थम् इत्युक्ते उत्पन्नम् ऊर्ध्वीभूतम्. अस्मिन् समरे उत्पन्नाः धूलिकणाः. उत्पन्नानि रजांसि. रजस् इति सकारान्त नपुंसकलिङ्गशब्दः. मनस् इति सदृशः. एतानि रजांसि इत्युक्ते एते धूलिकणाः. तच्छोणितम् इत्युक्ते राक्षसानां शोणितं. राक्षसानां रक्तम्. तस्य रक्तस्य याः सर्वाः नद्यः. So huge amount of blood was flowing. So it was appearing like rivers of blood were flowing on that battlefield. अतः तस्य इत्युक्ते राक्षसानां शोणित इत्युक्ते रक्तस्य याः नद्यः तासु नदीषु धूलिकणाः उत्थाय यथा पतन्ति तथैव राक्षसाः अपि वानरसमूहेषु अपतन् इति अत्र आशयः अस्ति. यथा मया उक्तम् अत्र उपमया वर्णनं क्रियते. उपमेयं that's being compared is rakshamsi. उपमानं the one that's being compared to is rajamsi धूलिकणाः. समानधर्मः रक्तनद्यां पतनं. राक्षसाः अपि पतन्ति स्म, धूलिकणाः अपि पतन्ति स्म. उपमावाचकशब्दः तु इव तच्छोणित नदीषु इव इति अत्र वर्तते. अन्वयः इतराणि अपि रक्षांसि समरोत्थानि रजांसि तच्छोणित नदीषु इव वानरकोटिषु पेतुः. अर्थः अन्ये राक्षसाः अपि यथा रणे उत्पन्नाः धूलिकणाः राक्षसरक्तस्य नदीषु पतन्तः आसन् तथैव वानराणां कोटिसंख्याकेषु समूहेषु न्यपतन्. पुस्तके दत्तः अर्थः बहवो राक्षसाः वानरैः प्रयुध्य तैः हताः. यथा परागाः निहतानां राक्षसां रक्तप्रवाहे पतित्वा विनष्टाः तथा ते अपि इत्युक्ते राक्षसाः अपि विनष्टाः इति अत्र आशयः. रघुवंशस्य 12 सर्गस्य 83तमः श्लोकः. निर्ययावथ पौलस्त्यः पुनर्युद्धाय मन्दिरात् अरावणमरामं वा जगदद्येति निश्चितः. So very simple shloka. Now Ravana enters the battlefield and he takes an oath that either Rama is killed today or Ravana is killed today. इति आशयः अस्ति. निर्ययौ अथ पौलस्त्यः पुनः युद्धाय मन्दिरात् अरावणम् अरामं वा जगद् अद्य इति निश्चितः. अथ पौलस्त्यः सम्पूर्णं वाक्यमेव स्वीकरोमि. अथ पौलस्त्यः पुनः मन्दिरात् युद्धाय निर्ययौ. अथ इत्युक्ते अनन्तरं सर्वेपि राक्षसाः अम्रियन्त इति दृष्ट्वा अनन्तरं पौलस्त्यः इत्युक्ते रावणः पुनः पुनरेकवारम् आदौ किञ्चित् कालं यावत् सः युद्धं कृतवान् परन्तु इदानीं सः स्वगृहं प्रत्यागतवान् आसीत्. तस्मात् मन्दिरात् इत्युक्ते नाट् टेम्पल्, मन्दिरम् इत्युक्ते भवनं गृहं. निशान्तवस्य सदनं भवनागारमन्दिरम् इति अमरकोशे निर्देशः अस्ति. गृहं भवनं स्वकक्षः. तस्मात् स्वगृहात् स्वमन्दिरात् युद्धाय इत्युक्ते युद्धं कर्तुं. कर्मपदस्य चतुर्थी विभक्तिः अस्ति अत्र. युद्धं कर्तुं
निर्ययौ या इति धातोः लिट्लकारस्य रूपं निरगच्छत्, बहिः गतवान्, युद्धभूमिं गतवान् इति आशयः। अतः राक्षसानां वधान् दृष्ट्वा रावणः इदानीं स्वगृहात् युद्धार्थं निरगच्छत्। कीदृशः अयं रावणः? तेन अयं निश्चयः कृतः आसीत्, अद्य जगत् अरावणम् अरामं वा इति निश्चितः। अद्य टुडे अस्मिन् अहनि जगत् विश्वं पृथिवी लोकः अरावणम् अविद्यमानः रावणः यत्र, so the world will be without Ravana will be dead, or aramam avidyamanah ramah yatra. So bahuvrihi samasa, both of these words will come as visheshana to jagat. Kidrisham jagat, tadrisham jagat yatra ravanah na vidyate, nochit tadrisham jagat yatra ramah na vidyate. So it's a terminal battle, one of them will be dead. Iti nishchitah nirnayam krutavan nishchitavan. Atra पौलस्त्यः निश्चितः इति कर्तरिक्त प्रत्ययः अस्ति। वस्तुतः अत्र व्याकरणरूपेण कर्तरिक्त प्रत्ययः न संभवति, परन्तु वामनस्य काव्यालङ्कारसूत्रे अस्मिन् विषये किञ्चित् उक्तमस्ति। व्यवसितादिषु क्तः कर्तरि चकारात् इति किञ्चित् सूत्रं तत्र दीयते। अस्य कः अर्थः इति चेत् व्याकरणस्य किञ्चित् विशेषं नियमम् अधिकृत्य स्वीकृत्य अत्र कथञ्चित् कर्तरिक्त प्रत्ययः भवितुम् अर्हति इति आशयः। So all these Vyakarana aspects are not required. I just wanted to mention this, that this is not a common prayoga. You should not say aham nishchitaha in your spoken language. Nishchita ityatra kartarikta pratyah na sambhavati, parantu atra paulastyah nishchitaha iti kalidasena kartarikta prayoga krita asti, kathanchit tasya samadhanam kartum shakyate. अतः अत्र कः आशयः? अद्य रामस्य अथवा रावणस्य मृत्युः सुनिश्चितः अस्ति। जगति रामः रावणः च इति द्वौ अपि न भवेताम् इति निर्णयः तेन कृतः, तादृशः रावणः. So very simple shloka. Ravana goes on the battlefield by deciding that either I will die or I will kill Rama. कः अन्वयः? अथ अद्य रावणम् अरामं वा जगत् इति निश्चितः पौलस्त्यः मन्दिरात् पुनः युद्धाय निर्ययौ। अद्य रामस्य उत मम मृत्युः अवश्यं भविष्यति। जगति इतः परं रामः च रावणः च द्वौ अपि नैव भविष्यतः इति निर्णयं कृत्वा रावणः स्वगृहात् युद्धभूमिं प्रति प्रतस्थे। अद्य जगत् अरावणम् अरामं वा भविष्यति इति निश्चित्य एव रावणः गृहात् निरगात् इति पुस्तकस्थः अर्थः। रघुवंशस्य 12 सर्गस्य 84तमः श्लोकः। रामं पदातिमालोक्यं लङ्केशं च वरूथिनं हर्युग्यं रथं तस्मै प्रजिघाय पुरन्दरः। पुनरेकवारं सरलः श्लोकः। अत्र इन्द्रः स्वस्य रथं रामाय युद्धार्थं प्रेषितवान् इति आशयः अस्ति। रामं पदातिम् आलोक्य लङ्केशं च वरूथिनं हरियुग्यं रथं तस्मै प्रजिघाय पुरन्दरः। किं क्रियापदं? प्रजिघाय, अप्रेषयत् इति अर्थः अस्ति। किञ्चित् व्याकरणस्य अंशः अत्र वर्तते। हि इति स्वादिगणस्य धातुः हि नोति इति रूपं भवति। हि गतौ वृद्धौ च, टू गो एंड टू ग्रो इत्यस्मिन् अर्थे हि इति धातुः स्वादिगणे पंचमे गणे विद्यते। हिनोति इति तस्य रूपम्। अत्र गतौ इत्यस्मिन् एव अर्थे, परन्तु गच्छति इति न, गमयति इत्युक्ते प्रेषयति इत्यस्मिन् अर्थे अत्र प्रजिघाय इति रूपं प्रयुक्तमस्ति। सो जिघाय इति लिट् लकारस्य प्रथमपुरुष एकवचनस्य रूपं, तत्र प्र इति उपसर्गः संस्थाप्यते चेत् प्रजिघाय। अतः गतवान्, प्रगतवान् इति सामान्यरूपेण आशयः भवेत्, परन्तु अत्र गतवान् इति अर्थः नास्ति, प्रेषितवान् इति अर्थः अस्ति। So the original verb without the nich pratyaya is used in the meaning of the nich pratyaya. This is a very common technique seen in the Sahitya, and in grammar we call it as antarbhutanyanta prayoga.
ण्यन्त इत्युक्ते निजन्त, अंतर्भूत इत्युक्ते इंक्लूडेड इन द धातु इटसेल्फ। धातोः अर्थे एव निजन्तस्य अपि अर्थः समाविष्टः अस्ति इति अन्वयस्य कृते आवश्यकं चेत् तत्र अन्तर्भूतण्यन्ते प्रयोगः कृतः अस्ति इति उच्यते। सो वी आर नॉट सपोज्ड टू डू प्रयोगास लाइक दिस, परंतु अत्र अस्मिन् श्लोके नो चेत् अन्यत्र अपि काव्येषु यदि संदर्भेण ण्यन्तः अर्थः आवश्यकः परन्तु मूलं क्रियापदं तत्र दत्तमस्ति, तर्हि अंतर्भूतण्यन्ते अयं प्रयोगः अस्ति इत्युक्ते मूलधातौ एव निजन्तस्य अर्थः समाविष्टः अस्ति इति उच्यते। सः एव विषयः अत्रापि दृश्यते। प्रजिघाय इत्युक्ते अगच्छत् इति न, अगमयत्, अप्रेषयत्, सेंट। कः प्रजिघाय? पुरन्दरः, इन्द्रस्य इदं नाम। यथा मया पूर्वमपि उक्तमस्ति, इन्द्रः इति पदवी अस्ति। इदानीं तस्मिन् सिंहासने यः उपविष्टः सः पुरन्दरः इति नामा इन्द्रः। पुरन्दरः इति शब्दस्य व्युत्पत्तिः पुरः दारयति। पुरः इत्युक्ते नगर्यः, असुराणां नगरीः नाशयति, डिस्ट्रॉयज द टाउन्स ऑफ असुराज इत्यस्मिन् अर्थे पुरन्दरः इति शब्दः सिद्ध्यति। अतः पुरन्दरः इन्द्रः प्रजिघाय कस्य कृते? रामाय, रामस्य कृते सः अप्रेषयत्। किम् अप्रेषयत्? हरियुग्यं रथम्। हरिः इत्युक्ते कपिलवर्णः। मया पूर्वम् अपि उक्तमस्ति, हरिशब्दस्य बहवः अर्थाः अमरकोशे दत्ताः सन्ति। अस्माभिः वानरः इत्यस्मिन् अर्थे हरिः इति शब्दः बहुवारम् अत्र अस्मिन्नेव सर्गे दृष्टः अस्ति। इदानीं कपिलवर्णः इत्यस्मिन् अर्थे अयं शब्दः प्रयुज्यते। सो येलोइश व्हाइट कलर इज कॉल्ड कपिल, तस्य वर्णस्य एते अश्वाः आसन्। हरियुग्यं, युग्य इत्युक्ते अश्वः। भिन्नैः प्रकारैः अस्य शब्दस्य व्युत्पत्तिः दातुं शक्यते। So there is a sutram in Ashtadhyayi that directly says yugya can be used to represent any animal that pulls something. It can be a chariot, so yugya would mean ashwa. It can be a cart, so yugya would mean say a bull or a cow, whatever. So in these meanings yugya can be used. So that's one way of derivation. अन्येन प्रकारेण युग इति शब्दः रथस्य कश्चन अवयवः इत्यस्य कृते प्रयुज्यते। tam yugam vahati, so that ashwa is attached to the yuga and it carries the yuga, and the yuga is attached to the rest part of the ratha, so ratha is also carried. अतः युगं वहति सः युग्यः, अस्मिन् अपि अर्थे अश्वः इति शब्दः सिद्ध्यति। तदर्थम् अपि तत्र सूत्रं वर्तते। अतः भिन्नैः प्रकारैः युग्यः इति शब्दस्य सिद्धिः भवितुम् अर्हति। हरियुग्यम् इत्युक्ते हरयः इत्युक्ते कपिलवर्णीयाः युग्याः यत्र सन्ति। हरिः इति कपिलवर्णः, परन्तु कपिलवर्णस्य पदार्थः इत्यस्मिन् अर्थे अपि गुणगुणवत् अभेदेन हरि इति शब्दः प्रयुज्यते। अतः हरयः युग्याः इत्युक्ते कपिलवर्णस्य अश्वाः यस्मिन् यत्र सन्ति तादृशः रथः इत्युक्ते हरियुग्यः रथः। रथः इत्युक्ते स्यन्दनम्। अतः यस्मिन् रथे कपिलवर्णस्य इत्युक्ते श्वेतपीत मिश्रितवर्णस्य अश्वाः अवर्तन्त तादृशं रथम् इन्द्रः रामस्य कृते अप्रेषयत्। Now this is a general meaning, परन्तु तत्र कथाभागः अस्ति यत् इन्द्रः स्वस्य एव रथं प्रेषयत्. So Indra sent not some random ratha but his own ratha along with his own sarathi of that ratha called Matali, whose reference will come in the upcoming shlokas. अतः इन्द्रः स्वस्य रथम् अप्रेषयत् इति अत्र आशयः अस्ति। कदा सः रथं प्रजिघाय? रामं पदातिम् आलोक्य लङ्केशं च वरूथिनम्। सः दृष्टवान् रामः पद्भ्यां चलन् युद्धं करोति, लङ्केशः तु रथमारूढः सन् युद्धं करोति। अतः रामस्य सकाशे अपि रथः भवेत् इति विचिन्त्य सः स्वस्य रथं रामाय अप्रेषयत् इति आशयः अस्ति। अतः रामं पदातिं, पदातिः इत्युक्ते पद्भ्यां गच्छति सः पदातिः। रामस्य सकाशे रथः नासीत्, रामः पद्भ्याम् एव गच्छन् युद्धं कुर्वन् आसीत्।
अतः सः पदाति। लङ्केशः इत्युक्ते रावणः, सः तु वरूथिनम्। वरूथिन् इति शब्दः अस्माभिः पूर्वम् अपि दृष्टः अस्ति। वरुथः इत्युक्ते लोहस्य विशिष्टम् आवरणं यत् रथस्य अग्रभागे विद्यते। रथगुप्तिः इति अमरकोशे तस्य निर्देशः कृतः अस्ति। A specific armor of metal or iron which is present in the front of ratha. इदानीं वरुथः इति शब्देन रथस्य एव निर्देशः भवति। सो रथस्य आवरणम् इत्युक्ते अत्र रथः इत्येव अत्र आशयः अस्ति इति व्याख्यानानि स्पष्टीकुर्वन्ति। अतः यद्यपि वरुथः इत्युक्ते रथस्य कश्चन अवयवः, तथापि अत्र अवयवभूतेन अवयवी रथः लक्ष्यते इति व्याख्यानानि स्पष्टीकुर्वन्ति। वरुथ शब्देन रथस्य एव ग्रहणं भवति इति अत्र आशयः अस्ति। एतादृशः वरुथः इत्युक्ते रथः अस्य अस्ति, सः वरूथिन्। तदस्य अस्ति इत्यस्मिन् अर्थे इन प्रत्ययः भवति। दण्ड बिकम्स दण्डिन्, वरुथ बिकम्स वरुथिन्। एतादृशः वरुथिन् इत्युक्ते रथः यस्य समीपे अस्ति तादृशः इत्युक्ते लङ्केशः रावणः। अतः इन्द्रः किं दृष्टवान्? रामं पदातिं। रामः पद्भ्यां चलन् युद्धं करोति। लङ्केशं वरूथिनम्, एवरीथिंग इज द्वितीया because all of that goes as a karma to alokya. लङ्केशं वरूथिनं, रावणः तु रथम् आरुह्य युद्धं करोति इति दृष्ट्वा रामस्य कृते इन्द्रः स्वस्य रथम् अप्रेषयत् इति अत्र आशयः। अन्वयः: लङ्केशं वरूथिनं रामं च पदातिम् आलोक्य पुरन्दरः तस्मै हरियुग्यं रथं प्रजिघाय। रावणं रथारूढं दृष्ट्वा, रामं च पद्भ्यां चलन्तं दृष्ट्वा पुरन्दरः रामाय स्वस्य कपिल अश्वयुक्तं रथं प्रेषयामास। पुस्तकस्थः अर्थः: इन्द्रः रथिनः रावणस्य अग्रतः पादचारिणं स्थितं रामम् आलोक्य तस्मै कपिलवर्णाश्वं स्वरथं प्रेषयति स्म। युद्धमर्यादाम् अनुसृत्य समयोः एव जन्यं युक्तं। जन्यम् इत्युक्ते युद्धं। समयोः, equivalent people should fight with each other. Somebody with a gada should not fight somebody else with a khadga. Somebody who is walking should not fight with somebody who is on the ratha. एते युद्धस्य नियमाः सन्ति। अतः युद्धमर्यादाम् अनुसृत्य समयोः इत्युक्ते तुल्ययोः एव युद्धं युक्तम् इति भावः इति पुस्तके अर्थः विव्रियते। रघुवंशस्य 12 सर्गस्य 85तमः श्लोकः। तमाधूतध्वजपटं व्योमगङ्गोर्मिवायुभिः देवसूतभुजालम्बी जैत्रम् अध्यास्तराघवः। इदानीम् इन्द्रेण यः रथः प्रेषितः अस्ति तं रथं रामः आरूढः। राम क्लैम्ड ऑन दैट रथ इत्येव अर्थः अस्ति, परन्तु कालिदासेन अस्यापि वर्णनं कृत्वा अत्र अस्मिन् श्लोके अयं विषयः स्थापितः वर्तते। तम् आधूतध्वजपटं व्योमगङ्गोर्मिवायुभिः देवसूतभुजालम्बी जैत्रम् अध्यास्त राघवः। अध्यास्त इति क्रियापदम् अधि उपसर्गपूर्वकः आस इति धातुः आस उपवेशने आस्ते इति तस्य लट्लकारस्य रूपं भवति। तत्र अधि उपसर्गपूर्वकः आस धातुः तस्य लङ्लकारस्य आस्त इति रूपं भवति। अध्यास्त इत्युक्ते आरोहत्, आरोहणं कृतवान् इति आशयः। कः अध्यास्त? राघवः इत्युक्ते रामः अध्यास्त। कुत्र? नो चेत् कम् अध्यास्त? तं। सो तम् अध्यास्त। पूर्वस्मिन् श्लोके रथम् इति निर्देशः वर्तते, सः एव अत्र अध्याहारः। अतः तम् इत्युक्ते तं रथम् अध्यास्त। कीदृशः अयं राघवः? प्रथमायां विद्यमानः अन्यः शब्दः देवसूतभुजालम्बी।
Sut with the dirgha ukara means Sarathi. Sut with Hrasva ukara is Apatyam, son. So Devasuta Bhujalambi, Devasutaha, Devasya Sutaha, Indrena Rathaha Preshataha Asit, Tena Rathena Saha Indraha Swasya Sarathim Api Apreshayat, Tasya Sarathehe Nama Matalihi Iti, Ataha Devasya Sutaha, Devasutaha, Indrasya Sarathihi, Matalihi, Tasya Bhujaha, Bhujaha इत्युक्ते हस्तः, Tasya Bhujam Alambate. So Matali was sitting in the chariot. Matali extended his hand, and by taking the help of Matali's hand, Rama climbed the Ratha. So Devasuta Bhujam Alambate iti Shilam Asya. Saha Devasuta Bhujalambi. I missed out Suta word over here. Saha Devasuta Bhujalambi इत्युक्ते देवसूतस्य हस्तं मातलेः हस्तं तस्य आश्रयं तस्य आधारं स्वीकुर्य यः रथम् आरोहत् सः देवसूतभुजालम्बी रामः इति रामस्य अत्र वर्णनं कृतम् अस्ति। इदानीम् अन्ये विद्यमानाः शब्दाः रथस्य वर्णनं कुर्वन्ति। कीदृशं रथम् अध्यास्त? सो शब्दद्वयं जैत्रं रथम and व्योमगंगोर्मि वायुभिः आधूतध्वजपटं रथम. So total 3 words. There is tam, which is to be linked with the ratham, that's the main karma, and 2 more visheshanas. Jaitram iti ekam visheshanam, व्योमगंगोर्मि वायुभिः आधूतध्वजपटम इति अपरं विशेषणम्. अतः राघवः कीदृशं रथम् अध्यास्त? जैत्रं रथम् अध्यास्त. Understand this word. जीजयति इति धातोः तृच् प्रत्ययः क्रियते चेत् जेतृ इत्युक्ते जयति सः जेता, जेतृ इति प्रातिपदिकम्. तत्र स्वार्थे अण प्रत्ययः भवति. जेतृ plus अण, this is a tadhita pratyay which is used in the swarthika sense, which means the meaning doesn't change. So jetru plus ana becomes jaitra. Yaha nityam jayati saha jaitraha. Kaha jaitraha? Ramah iti na. Rathaha. Rathasya visheshanam asti. So idamatra rathasya visheshanam. Ayam rathaha yuddhe nityam jayati. इत्युक्ते अस्मिन् रथे यः उपविश्य युद्धं करोति सः नित्यं युद्धे जयं प्राप्नोति इति अर्थः। अतः अत्र कालिदासेन किं सूचितं? व्हाट हैज ही पॉइंटेड आउट? अस्य रथस्य साहाय्येन अग्रे रामः अपि युद्धे जयं प्राप्स्यति इति अत्र कालिदासेन ध्वनितं. He has indicated this by simply using a very beautiful word called जैत्रम्. पुनः कीदृशं रथं सः अध्यास्त? व्योमगंगोर्मि वायुभिः आधूतध्वजपटम्. Let's take each word one by one. Vyomagangormi vayubhihi. In simple language, it means pavana, the vayu that was flowing in the air around or in the environment around. Parantu Kalidasena katham atra varnitamasti pashyamah. Vyoman ityukte akashaha. Vyoma Ganga ityukte Akasha Ganga, Milky Way. So he directly goes to the galaxy. Milky Way, Mandakini. Asyaha Akashagangaayaha Urmihi. Urmihi ityukte waves. Tarangaha, Bhangastarangaha Urmi. Iti Amarkoshe Nirdeshah asti. Ataha Vyomagangaayaha Urmihi. The waves of the Vyoma Ganga, the waves of the Milky Way. Because of that waves, the Vayu has been generated. So for the Vayu to be generated, some motion should be there. That primary motion is the motion of the Milky Way. Vyomagangayaha tarangaha tesham vayuhu, tesham taranganam vayuhu, vyomagangormi vayuhu. Akashagangayam tarangaha santi, taihi tarangaihi tatra vayuhu vahati, saha vayuhu, vyomagangormi vayuhu. Taihi vayubhihi, because of those streams of vayus, the flag on the ratha of Indra, or now the ratha of Rama, was blowing or was shivering, was moving.
सो तेन वायुना, नो चेत् अनेके तरंगाः, अतः तैः वायुभिः, व्योम गंगोर्मि वायुभिः, आकाशगंगायाः ये तरंगाः, तैः यः वायुः वहति, तैः वायुभिः आधूतध्वजपटं रथम्। आधूत इत्युक्ते कंपितः। धू इति धातुः अस्ति, क्त प्रत्ययान्तरूपं, परन्तु अमरकोशे आधूत इति शब्दः दृश्यते। वेल्लित प्रेङ्खित आधूत चलित आकम्पित धूते इति तत्र पङ्क्तिः वर्तते। आधूतः इत्युक्ते कंपितः। केन कंपितः, नो चेत् केन आधूतः? व्योम गंगोर्मि वायुभिः. So now observe, before even I go ahead, you can spot that this is asamartha samasa. आधूत ध्वजपटम इत्यत्र आधूत इति एकः एव शब्दः व्योम गंगोर्मि वायुभिः इत्यनेन सह अन्वेति। व्योम गंगोर्मि वायुभिः आधूतः, shaking, shivering, moving because of the vayu generated by the tarangas of the Akasha Ganga. एतादृशः आधूतः ध्वजपटः। ध्वजः इत्युक्ते पताका, पटः इत्युक्ते वस्त्रं। सो ध्वजस्य वस्त्रम् आकाशगंगायाः तरंगैः उत्पन्नैः वायुभिः ध्वजस्य वस्त्रं कंपनं कुर्वत् आसीत् इति अत्र अस्य सर्वस्य आशयः अस्ति। and all this has to be linked with the ratha. सो आधूत ध्वजपटः रथः। आधूतं ध्वजपटं यस्य सः इत्युक्ते the one whose flag was shivering. आधूतं ध्वजपटं यस्य सः रथः, तस्य द्वितीयैकवचनम् आधूत ध्वजपटं रथम्. So now you can understand again that this is asamartha samas over here. व्योम गंगोर्मि वायुभिः इति शब्दः रथेन सह न अन्वेति. Ratha has nothing to do with the currents of the Milky Way and the Vayu. केवलं रथे विद्यमानः ध्वजः तत्र कंपनं करोति तेन वायुना. अतः व्योमगंगोर्मि वायुभिः इति शब्दः आधूत इत्युक्ते कंपित इत्यनेन सह एव अन्वेति, इत्यनेन सह एव समस्यते। आधूत ध्वजपटः इत्यनेन तस्य अन्वयः न भवति, अतः आधूत ध्वजपटः इति शब्दः अत्र असमर्थ समासे अस्ति। अयं शब्दः रथस्य निर्देशं करोति, कंपनस्य निर्देशं न करोति। अस्तु नाम अत्र अन्वयेन अस्य अवगमनम् अवश्यं भवति. So we have seen, I think, multiple examples of asamartha samasa in this particular sarga. यत्र यत्र सन्दर्भेण शब्दस्य अर्थस्य अवगमनं भवति तत्र तत्र सामान्यतः असमर्थ समासः भवति चेदपि दोषः नास्ति। कुत्र नास्ति? काव्येषु नास्ति। अस्माकं वाक्येषु तु एतादृशः समासः न करणीयः. Gurukulam and so on are actually some major exceptions where this kind of asamartha samasa is allowed, but otherwise एतादृशः असमर्थ समासः केवलं काव्ये विद्यमानान् शब्दानां स्पष्टीकरणार्थम् एव अस्माभिः प्रयोक्तव्यः. एनीवे, कः अर्थः? आकाशगंगायाः तरंगैः निर्मितैः वायुभिः यस्य ध्वजस्य पटः कंपमानः आसीत् तादृशं रथम् इत्युक्ते व्योमगंगोर्मि वायुभिः आधूतध्वजपटं रथं रामः आरोहत् इति आशयः. अन्वयं पश्यामः. तं व्योमगंगोर्मि वायुभिः आधूतध्वजपटं जैत्रं देवसूतभुजालम्बी राघवः अध्यास्त. आकाशगंगायाः तरंगैः निर्मितैः वायुभिः यस्य पताकायाः वस्त्रं कंपमानम् आसीत् तथा च यः जयस्य साधनम् आसीत् इत्युक्ते नित्यं जयति स्म तं रथं रामः इन्द्रस्य सारथेः इत्युक्ते मातलेः हस्तस्य आधारेण आरोहत्. रामः इन्द्रेण प्रहितं जयशीलं, जयति इत्येव शीलम् इति जयशीलं रथं मातलिहस्तम् आलम्ब्य अधिष्ठितवान् इति पुस्तकस्थः अर्थः. रघुवंशस्य 12 सर्गस्य
षडशीतितमः श्लोकः। मातलिस्तस्य माहेन्द्रम् आमुमोच तनुच्छदम् यत्रोत्पलदलक्लैब्यम् अस्त्राण्यापुः सुरद्विषाम्. So again, just like the previous shloka, the storyline is very simple. Matali, that is Indra's Sarathi, gave some armor, some protective cover that is typically used in the battlefield. So he gave that to Rama. That's the simple meaning. Now Rama is going to fight, so he needs some protective armor. So Matali gave that Indra's armor, which came along with the Ratha, to Rama. इत्येव आशयः अस्ति, परन्तु तस्य कवचस्य कथं सुन्दररूपेण वर्णनं कालिदासेन कृतमस्ति पश्यामः। मातलिः तस्य माहेन्द्रम् आमुमोच तनुच्छदम् यत्र उत्पलदलक्लैब्यम् अस्त्राणि आपुः सुरद्विषाम्। आमुमोच इति क्रियापदम्। मातलिः तस्य माहेन्द्रम् आमुमोच। आमुमोच इत्युक्ते बबन्ध, अबध्नात्, he tied that. अत्र अस्मिन् सन्दर्भे tied इत्युक्ते made Rama wear that. So he took it and tied it around Rama, in the sense Ramena saha dharanam karitavan. So he gave it to Rama and then Rama wore it on his body. इति आशयः। मुच इति धातुः लिट् लकारस्य रूपमस्ति मुमोच इति। कः आमुमोच? मातलिः, इन्द्रस्य सारथिः। इन्द्रेण स्वरथः रामस्य कृते प्रेषितः अस्ति। तस्य रथस्य सारथ्यं मालतिना एव क्रियते स्म। तस्यैव हस्तस्य आधारेण रामः रथम् अपि आरोहत् इति अस्माभिः दृष्टम्। एषः मातलिः किम् आमुमोच? रामाय किं दत्तवान्? माहेन्द्रं तनुच्छदम्। माहेन्द्रम् इत्युक्ते महेन्द्रस्य इदम्। महेन्द्रः, महान् च असौ इन्द्रः, इसेन्शियली इन्द्रः। इन्द्रस्य तनुच्छदम्। तनुः इत्युक्ते शरीरं, छदम् इत्युक्ते आवरणं, संवरणं। छादयति इति छदः, the one that covers. So तनोः छदः, शरीरस्य कवचं, शरीरस्य आवरणम् इन्द्रस्य आसीत्, परन्तु रथेन सह मातलिः इन्द्रस्य कवचम् अपि पृथिव्याम् आनीतवान्। तत् कवचं सः रामाय प्रदत्तवान् इति अत्र आशयः। इन्द्रस्य सारथिः इन्द्रस्य कवचं बबन्ध इत्युक्ते दत्तवान्। कुत्र बबन्ध? तस्य इति शब्दः अस्ति। मातलिः तस्य इत्युक्ते रामस्य शरीरे बबन्ध इति आशयः। मातलिः इन्द्रस्य कवचं रामस्य शरीरे बबन्ध। Here is where our imagination ends and here is where Kalidasa's imagination starts. See the next line. कीदृशम् इदम् इन्द्रस्य कवचम् यत्र सुरद्विषाम् अस्त्राणि उत्पलदलक्लैब्यम् आपुः. This entire second line. यत्रोत्पलदलक्लैब्यम् अस्त्राण्यापुः सुरद्विषाम्। यत्र सुरद्विषाम् अस्त्राणि उत्पलदलक्लैब्यम् आपुः। क्रमेण पश्यामः। सुरद्विष इत्युक्ते असुरः, सुरान् द्वेष्टि। द्वेष्टि इत्युक्ते द्वेषं करोति, तान् शत्रुस्वरूपं मन्यते इति आशयः। सुरां द्वेष्टि, सुरद्विष इति प्रातिपदिकं, प्रथमैकवचनं सुरद्विट्, सुरद्विषाम् इति तस्य षष्ठी बहुवचनम् असुराणाम्। सुरद्विषाम् असुराणाम् अस्त्राणि, शस्त्राणि, आयुधानि आपुः प्राप्तवन्तः इति आशयः। यत्र राक्षसानाम् अस्त्राणि प्राप्तवन्तः। किं प्राप्तवन्तः? That is given in that very beautiful word उत्पलदलक्लैब्यम्। क्लैब्यम् इत्युक्ते नपुंसकत्वम्। सुरद्विषाम् इत्युक्ते राक्षसानाम् अस्त्राणि यत्र नपुंसकत्वं प्राप्तवन्तः। कीदृशं नपुंसकत्वं? What a beautiful explanation. He says, if you take petals, say rose petals, or the reference over here is Neela Kamala. If you take the petals of a blue lotus and if you throw them at somebody as a weapon, then nothing will happen to that person whatsoever. On the other hand, those petal itself will get broken.
So you don't have to worry about how weak the person in front of you is. The fact is that the petals of rose, or atra nirdeshaha, the petals of blue lotus cannot be used as a shastra. When it comes to being used as a shastra, when it comes to being used for doing some parakrama attack, the utpala dalas, the petal of the blue lotus, are napumsaka. Napumsaka ityukte tadrisham karyam kartum asamarthaah santi. तादृशं नपुंसकत्वं राक्षसाणाम् अस्त्रेषु आगतम्। एतादृशी शक्तिः तस्मिन् कवचे आसीत् इति आशयः। सो इन्द्रस्य कवचं कीदृशमासीत्? यत्र सुरद्विषामस्त्राणि उत्पलदलक्लैब्यम् आपुः। उत्पलम् इत्युक्ते नीलकमलं, ब्लू लोटस, दलं पेटल्स, शकलं पत्रम्, उत्पलदलम् इत्युक्ते नीलकमलस्य पत्रम्, तेषां नपुंसकत्वं। सो उत्पलदलानां क्लैब्यं, नीलकमलदलानां नपुंसकत्वम्। नीलकमलस्य दलानि अतिकोमलानि सन्ति, तानि प्रहारं कर्तुम् इत्युक्ते कीदृशमपि पराक्रमं कर्तुं सर्वथा अनर्हाणि, नाट् एलिजिबल। एतादृशः एव गुणः तेषां नीलकमलदलानां क्लैब्यं नपुंसकम् इति नाम्ना निर्दिष्टः अस्ति। एतादृशं नीलकमलदलसदृशं क्लैब्यम् अस्त्रेषु आगतम् इति दृश्यते स्म। एतादृशं तस्य कवचस्य शक्तिः आसीत्। सो नीलकमलानां यत् क्लैब्यं, तदेव क्लैब्यं राक्षसानाम् अस्त्रेषु अपि प्राविशत्। कथमिति चेत् इन्द्रस्य कवचं तादृशम् आसीत् यत्र राक्षसानाम् अस्त्राणि नीलकमलदलसदृशानि, इत्युक्ते आघातं कृत्वा स्वयमेव जीर्णानि भवन्ति स्म इति आशयः। अस्त्राणाम् अपेक्षया कवचस्य शक्तिः बहुमात्रया अधिका आसीत् इति अत्र अर्थः। अन्वयः, यत्र सुरद्विषाम् अस्त्राणि उत्पलदलक्लैब्यम् आपुः, तत् माहेन्द्रं तनुच्छदं मातलिः तस्य इत्युक्ते रामस्य आमुमोच। इन्द्रस्य सारथिः मातलिः, टाइपिंग मिस्टेक हियर, मातलिः रामम् इन्द्रस्य कवचम् अधारयत्। तस्य कवचस्य शक्तिः एतादृशी आसीत् यत् तदुपरि राक्षसैः क्षिप्तानि अस्त्राणि क्षिप्तानां कमलदलानां सदृशानि एव जीर्णानि भवन्ति स्म। मातलिः इन्द्रदत्तं कवचं रामं धारयामास, यस्मिंश्च कवचे राक्षसैः प्रयुक्तानि सर्वाणि अपि अस्त्राणि उत्पलदलानि इव अकठोराणि भवन्ति इति आशयः। रघुवंशस्य 12 सर्गस्य 87तमः श्लोकः। अन्योन्यदर्शनप्राप्त विक्रमावसरं चिरात् रामरावणयोर्युद्धं चरितार्थम् इवाभवत्। इदानीं रामः रावणः च युद्धभूमौ परस्परं प्रति युद्धं कर्तुम् आगतौ इति आशयः। अन्योन्यदर्शनप्राप्त विक्रम अवसरं चिरात् रामरावणयोः युद्धं चरितार्थम् इव अभवत्। प्रथमं वाक्यं रामरावणयोः युद्धं चरितार्थम् इव अभवत्। रामरावणयोः, अत्र द्वन्द्वसमासः अस्ति। रामश्च रावणश्च इति रामरावणौ, तयोः इत्युक्ते षष्ठीद्विवचनं रामरावणयोः युद्धं रणः, चरितार्थं, चरितः अर्थः यस्य सः, चरितः इत्युक्ते सफलः, अर्थः इत्युक्ते प्रयोजनं, रामरावणयोः युद्धं सफलम् अभवत्। नौ युद्धं सफलम् अभवत् इत्युक्ते कः अर्थः? युद्ध is a non-living entity. युद्धं सफलम् अभवत्. This might be a common prayoga in some of the local languages. However, अत्र आशयः रामः रावणं दृष्ट्वा कृतार्थः अभवत्, रावणः च रामं दृष्ट्वा कृतार्थः अभवत्. So Rama thought that his prayojana of coming over there was safala,
when Ravana was in front. And similarly, Ravana saw that if Rama is killed, Sita can be mine. So the best way to end this battle is to kill Rama, and therefore Ramam agre दृष्ट्वा तत्र तस्य प्रयोजनं सफलं जातम्. अतः अत्र युद्धस्य साफल्यत्वेन रामरावणयोः परस्परं प्रति साफल्यं गम्यते. This is also utpreksha. So this doesn't look like the utprekshas that we have seen so far, parantu atrapi tadrishameva asti. So one typical example that we saw, the bridge was appearing like a shesha. So that was utpreksha. Atrapi Safalya of Rama and Ravana was appearing like the Safalya of the Yuddha. So atrapi etadrishi utpreksha eva asti. Samanya rupena, when some kind of feeling or quality on the living beings is equated to that on the non-living beings, or the reverse, we say it is utpreksha. So atra Rama Ravanayoho parasparam prati safalyam iti ashayah asti. परंतु किमुच्यते युद्धस्य साफल्यम् इति उच्यते. इयम् उत्प्रेक्षा अस्ति. रामरावणयोः युद्धं सफलम् इव अभवत्. इव शब्देन अत्र उत्प्रेक्षा निर्दिश्यते. Again, all this is for your information. Nothing of this is required in your actual exam. So कीदृशं युद्धं? चिरात्. चिरात् प्रतीक्षमाणं युद्धं. So that particular fight between Rama and Ravana, everybody was waiting for that for a quite long time. So यस्य बहुकालं यावत् प्रतीक्षा आसीत् तादृशं युद्धम् इत्युक्ते चिरात् प्रतीक्षमाणं युद्धम् इति युद्धस्य एकं विशेषणम्. पुनः कीदृशं युद्धम्? So the remaining part of the first line, अन्योन्य दर्शन प्राप्त विक्रमावसरं युद्धम्. अन्योन्य दर्शनम परस्परयोः दर्शनम. अन्योन्यम इत्युक्ते परस्परम, दर्शनम इत्युक्ते दृष्टिः वीक्षणम. सो अन्योन्यस्य दर्शनम, रामेण रावणस्य, रावणेन च रामस्य कृतं दर्शनम इति परस्पर दर्शनम. अनेन परस्पर दर्शनेन प्राप्तः विक्रमावसरः. प्राप्तः इत्युक्ते लब्धः, विक्रमस्य इत्युक्ते पराक्रमस्य, अवसरः समयः. अन्योन्य दर्शनेन प्राप्तः विक्रमस्य अवसरः यस्मिन्. एवरीथिंग हैज टू बी लिंक्ड टुगेदर बाय अ बहुव्रीहि समास. किमर्थमिति चेत् युद्धस्य विशेषणमस्ति. अतः अन्योन्य दर्शन प्राप्तः विक्रमावसरः यस्मिन्, तत् अन्योन्य प्राप्त विक्रमावसरं युद्धं परस्परयोः दर्शनेन अहम् एनम् अवश्यं हनिष्यामि इति चिन्तयित्वा स्वस्य विक्रमं प्रदर्शयितुं रामस्य कृते रावणस्य च कृते च अवसरः यत्र लब्धः तादृशं युद्धं चिरात् प्रतीक्षमाणं तथा च अन्योन्य दर्शनेन प्राप्तः विक्रमावसरः यत्र विद्यते तादृशम् इदं युद्धम्. कुत्रचित् केषुचन व्याख्यानेषु चिरात् इति शब्दः अन्योन्य दर्शन इत्यनेन सह अपि अन्वितः दृश्यते. सो परस्पराणां दर्शनं बहुकालादनन्तरम् अभवत्. बहुकालादनन्तरम् इति किमर्थं? पूर्वम् एकवारं युद्धभूमौ किञ्चित् समयं यावत् रावणः आगतः आसीत्. इदानीं बहुकालादनन्तरं पुनः अन्योन्य दर्शनम् अभवत्. But if you do that, again this becomes an asamartha samasa, because chirat अन्योन्य दर्शन is the anvaya. Anyonya darshana prapta vikramavasaram will not be the anvaya over here. So chirat iti shabdaha yadi अन्योन्य दर्शनम इत्यनेन सह अन्वियात् तर्हि असमर्थ समासः भवति. परन्तु तादृशं नावश्यकम्. You can link the word chirat to yuddham separately. Chirat pratikshamaणं yuddham. And you can link the word anyonya darshana prapta vikramavasaram again to yuddham. In other words, you can actually link chirat to directly anyonya darshana prapta vikramavasaram. You don't need to link chirat to one fragment of that, because if you end up in linking it to only one fragment, it will become asamartha samasa. एतादृशः असमर्थ समासः व्याख्यानेषु कुत्रचित् प्रदर्शितः वर्तते, परन्तु तादृशम् अत्र नावश्यकं. प्रतीक्षमाणम् इत्यस्य अध्याहारः क्रियते चेत् चिरात् प्रतीक्षमाणं युद्धम् इति अर्थः अवश्यं सिद्ध्यति. नो चेत् चिरात् जायमानं युद्धम् इति अपि कर्तुं शक्यते. बहुकालं यावत् तद् युद्धं प्रचलत् आसीत्, अतः चिरात् जायमानं युद्धम् इति अपि अत्र अन्वयः भवितुम् अर्हति. सम्पूर्णस्य श्लोकस्य अन्वयः रामरावणयोः चिरात् अन्योन्य दर्शन प्राप्त विक्रमावसरं युद्धं
चरितार्थम् इव अभवत्। रामरावणयोः मध्ये बहुकालात् प्रतीक्षमाणं तथा च परस्परयोः दर्शनेन यत्र स्वस्य पराक्रमं प्रदर्शयितुम् उचितः समयः लभ्यमानः आसीत् तादृशं युद्धम् अभवत् यत् मन्ये, बिकॉज दिस इज उत्प्रेक्षा वी विल से मन्ये रामं रावणं च कृतार्थम् अकरोत्। बहोः कालादनन्तरं परस्परदर्शनेन उभयोः अन्योन्य आक्रमणे अवसरः प्राप्तः। फलतः रामरावणयोः भीषणं युद्धम् अभवत् इति पुस्तके दत्तः अर्थः।